शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। नूतनजलधररुचये गोपवधूटीति पूर्वचौराय तस्मै कृष्णाय नमः। संसारमहीनस्य बीजाय चूडामणि कृतविधुर्बलजी कृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। लक्ष्मीपादयुगं प्रणम्य पितरं श्रीबालकृष्णाभिधं भारद्वाजकलाम्बुधौ विधुमिव श्रीगौरवास्याम्बुजात् ज्ञात्वा शेषमितं मतेन वचसा सिद्धान्तमुक्तावली गूढार्थां स्तनुते यथामति महादेवः परेषां मुदे। लिंगम् अनुमितिकरणमिति अत्र प्राचीनास्तु व्याप्यत्वेन ज्ञायमानं लिंगम् अनुमितिकरणमिति वदन्ति। अनुमितो परामर्शमात्रं न हेतुः अपितु लिंगपरामर्शः। परामर्शः इति नाम किं? लिंगपरामर्शः, लिंगविषयकः परामर्शः। तथा च विशिष्टस्य कारणताग्रहे विशेषणस्यापि कारणताग्रहात् परामर्श्यमानलिङ्गस्यापि लिङ्गपरामर्शस्य वा हेतुता इत्यत्र विनिगमनाविरहा तु उभयोः हेतुता सिद्धौ। नाम तत्र विशिष्टस्य यदा हेतुत्वं तदा विशेषणस्यापि हेतुत्वं सिद्ध्यति। विशिष्टस्य यदा कारणत्वं सिद्ध्यति तदा विशेषणस्यापि कारणत्वं सिद्ध्यति। यदि लिंगविषयक परामर्शरूप विशिष्टस्य कारणत्वं सिद्ध्यति तर्हि परामर्श्यमानं लिंगमपि कारणम् इति सिद्ध्यति। तर्हि इदानीं किं परामर्श्यमानं लिंगं कारणं वा उत लिंगविषयकः परामर्शः कारणं वा इत्यत्र विनिगमनाविरहे लाघवात् परामर्श्यमानं लिंगमेव कारणं भवेत्। लिंगविषयक परामर्शापेक्षया लिंगं कारणम् इति सुलभम् इति लघुभूतम्। हेतुता इत्यत्र विनिगमनाविरहा तु उभयोः हेतुता सिद्धौ। तत्र च व्यापाराभावात् न परामर्शकारणता अपि लिंगस्यैवेत्याशयः। तर्हि यदि परामर्शस्य कारणत्वं नाम लिंगविषयक परामर्शस्य यदि कारणत्वं तर्हि तस्य करणत्वं न स्यात्। किमर्थं? व्यापारवदसाधारणं करणम्। अतः यदि लिंगस्य कारणत्वं स्वीक्रियते तर्हि लिंगं करणं तज्जन्यः व्यापारः। किमर्थं? परामर्शे लिंगं विषयः इति कृत्वा तज्ज्ञानं कारणं भवति। अन्तितो गत्वा लिंगेन विना लिंगज्ञानं, लिंगज्ञानेन विना लिंगपरामर्शः न सम्भवति इति कृत्वा परम्परया वा भवतु तज्जन्यत्वं लिंगजन्यत्वं लिंगविषयकपरामर्शे अस्ति। लिंगजन्यत्वं लिंगविषयकपरामर्शस्य तज्जन्यजनकत्वमपि परामर्शः। अतः परामर्श लिंगपरामर्शरूप व्यापारवत् लिंगम् इति कृत्वा तत्र ज्ञायमानं लिंगमेव कारणं भवतु इति एतद् मनसि निधाय लिंगपरामर्शजन्यत्वे सति लिंगपरामर्शजन्य अनुमितिजनकत्वं न लिंगपरामर्श लिंगजन्यत्वे सति लिंगजन्य अनुमितिजनकत्वं लिंगपरामर्शे लिंगपरामर्शवत्वं लिंगे इत्यतः व्यापारवदसाधारणकारणत्वं यदस्ति तत् लिंगे आगच्छति इत्यतः ज्ञायमानं लिंगं कारणं भवतु इति प्राचीनानाम् अभिप्रायः इति। लिंगस्य अनुमितिकरणत्वे युक्तिमाह अनागतादिलिंगेन इति। तदानीम् अभावात् यद्यपि अनुमितो लिंगं करणं स्यात् तदा अनागतेन विशिष्टेन च अनुमितिर्न स्यात्। अनुमितिकरणस्य लिंगस्य तदानीम् अभावात् नाम तदेव यदि अनुमितो लिंगं कारणं स्यात् तदा करणं स्यात् तदा अनागतेन लिंगेन अथवा अतीतेन वा लिंगेन विनष्टेन वा लिंगेन लिंगपरामर्शः इति न भवति इत्यतः तत्र तद् अनागतादिलिंगेन न स्याद् अनुमितिस्तदा इति उक्तं। न च परामर्शरूपव्यापारसम्बन्धेन तदानीं लिंगमस्ति एव इति वाच्यं। भवतु विनष्टे लिंगे अनागते वा लिंगे तत्र लिंगविषयकः परामर्शस्तु अस्ति खलु, व्यापारः अस्ति खलु। अतः व्यापारद्वारा तस्य तु कारणत्वं सम्भवत्येव खलु। यद्यपि इदानीं लिंगं नास्ति, धूमः नष्टः, तथापि नष्टधूमविषयकः परामर्शः अस्ति। तर्हि नष्टधूमविषयकपरामर्शे द्वारा नष्टस्य धूमस्य कारणत्वं भवतु। नाम कारणत्वं वक्तव्यं चेत् कारणाव्यवहित कार्याव्यवहित पूर्ववर्तित्वं वक्तव्यम्। अव्यवहितपूर्ववर्तित्वं न साक्षात् स्यात् किन्तु परम्परया परम्परया भवतु इति चेत् अतीतादिलिंगस्य परामर्शजनकतया परामर्शस्य तद्व्यापारत्वासम्भवात्। अतीतादिलिंगस्य परामर्श अजनकतया तदुच्यते। अतीतादिलिंगं यदस्ति तत् परामर्शजनकं न भवति इति कृत्वा लिंगजन्यत्वं परामर्शस्य इति वक्तुं नैव शक्यते। तावदेव न इदमुपलक्षणं लिंगस्य हेतुत्वे चैत्रीयपरामर्शविषयात् लिंगात् मैत्रस्य अनुमितिप्रसङ्गः।
इदानीं यदि लिङ्गं कारणं तर्हि चैत्रस्य परामर्शः अस्ति, तादृशपरामर्शविषयकं लिङ्गमस्ति। तर्हि चैत्रीयपरामर्शकलिङ्गात् मैत्रस्य अनुमित्यापत्तिः। तद्वारणार्थं किमपि वक्तव्यं स्यात्, तत्र बहु गुरुभूतं स्यात्। नाम यत् समावेत लिङ्गविषयकः परामर्शः तस्यैव अनुमतिः इत्यादिकं किमपि वक्तव्यम्। तदेव लिङ्गविषयकपरामर्शः कारणमिति स्वीक्रियते चेत् तत्तत् पुरुषीयत्व निवेशयतु गौरवं तदेव यत् समवेत इति तत्तत् पुरुषीय चैत्रीयपरामर्श्यमानलिङ्गात् चैत्रस्य अनुमतिप्रसङ्गः चैत्रस्यैव अनुमतिः इति एवं रूपेण तत्तत् पुरुषीयत्वं निवेशनं। तत्तत् पुरुषीयत्वं निवेश्यते चेत् अनुगतकार्यकारणभावः किमपि नास्ति, गुरुभूतं। तदेव अस्मन्मते तु नाम लिङ्गविषयकः परामर्शः कारणमिति मते तु सामानाधिकरण्यप्रत्यासत्या हेतुहेतुमद्भावेनैव अतिप्रसङ्गाभावात् न तत्पुरुषीयत्वनिवेशः इति लाघवमित्यपि बोध्यम्। नाम समवायसम्बन्धेन अनुमितिं प्रति समवायसम्बन्धेन लिङ्गपरामर्शः कारणम्। तर्हि चैत्रे अनुमितिः भवेत् चेत् तत्र चैत्रे परामर्शः अपेक्षितमित्यभिप्रायः। तर्हि चैत्रीयपरामर्शात् मैत्रस्य अनुमतिप्रसङ्गः इत्यादिकं तद्वारणार्थं तत्पुरुषीयत्वनिवेशनादिप्रयुक्त गौरवोऽपि नास्ति इत्यतः लिङ्गविषयकः परामर्शः कारणमिति सिद्धम्। सामानाधिकरण्यप्रत्यासत्य नाम कार्यकारणयोः सामानाधिकरण्यम्। तत्तत्पुरुषीयत्वम् अनिवेश्यैव तत्र कार्यकारणभावः सम्भवति। समवायसम्बन्धेन अनुमितिं प्रति समवायसम्बन्धेन लिङ्गपरामर्शः कारणमिति सामानाधिकरण्यप्रत्यासत्य अनुमितिः तत्र समवायसम्बन्धेन लिङ्गपरामर्शः इति कार्यकारणं। तत्र तत्तत्पुरुषीयत्वं न निवेश्यते खलु इति कृत्वा क्लेशः नास्ति इति जातम्। व्याप्यस्य पक्षवृत्तत्वधीः परामर्श उच्यते इति। तच्च पक्षे व्याप्यः तदेव व्याप्तिविशिष्टस्य पक्षेण सह वैशिष्ट्यावगाहि ज्ञानम् अनुमितो जनकं तच्च पक्षे व्याप्यः इति ज्ञानं पक्षो व्याप्यवान् इति ज्ञानं वा। नाम पक्षविशेष्यकपरामर्शः व्याप्यविशेष्यकपरामर्शः इति द्वेधा भवितुमर्हति इत्युक्तम्। तच्च व्याप्यस्य पक्षेण सह वैशिष्ट्यावगाहि ज्ञानं च द्विविधं भवितुमर्हति। ननु परस्परं व्यभिचारः नाम इदानीं किं जातं व्याप्ये पक्षः व्याप्यवान् व्याप्ये पक्षः व्याप्यवान् इति द्विविधपरामर्शः इति जातः। इदानीं द्विविधः परामर्शः। तर्हि पक्षे व्याप्यः इति परामर्शसत्त्वे पक्षे व्याप्यवान् पक्षः वह्निव्याप्य धूमवान् पर्वतः इति धूमः पर्वतवृत्तिर्धूमः वह्निव्याप्यः पर्वतवृत्तिर्धूमः वह्निव्याप्यः इति द्वेधापि परामर्शः भवितुमर्हति। पर्वतवृत्तिः धूमः वह्निव्याप्यः इति द्विविधः अपि परामर्शः सम्भवति। तर्हि एकविधपरामर्शसत्त्वे अपरविधपरामर्शस्य अभावेपि अनुमितिरूपकार्योत्पत्त्या व्यतिरेकविधः। वह्निव्याप्य धूमवान् पर्वतः इति परामर्शसत्त्वेपि पर्वतवृत्तिः धूमः वह्निव्याप्यः इति परामर्श अभावेपि कार्योत्पत्त्या पर्वतो वह्निमान् इति कार्योत्पत्त्या व्यतिरेकव्यभिचारः इति परस्परव्यभिचारः। इति चेत् अनुमितिस्तु पक्षे व्याप्यः इति ज्ञानात् पक्षे साध्यमित्याकारिका पक्षो व्याप्यवान् इति ज्ञानात् पक्षः साध्यवान् इत्याकारिका। तर्हि किं जातं पक्षे वह्निव्याप्यः इति ज्ञानं पर्वतवृत्तिः इति वा भवतु पर्वते वह्निव्याप्यधूमः इति ज्ञानात् पर्वते वह्निः इति अनुमितिः वह्निव्याप्यधूमवान् पर्वतः इति ज्ञानात् पर्वतो वह्निमान् इति अनुमितिः इति परस्परं तत्र कार्यकारणभावः इति कृत्वा न व्यभिचारः इति एकं समाधानं। तदेव उच्यते अनुमितिस्तुति कार्यतावच्छेदकस्य परस्पर अनुमितिव्यावृत्तत्वात् न व्यभिचारः। कार्यतावच्छेदकं किं पक्षे नाम पक्षविशेष्यक साध्यप्रकारक अनुमितित्वं वा साध्यविशेष्यक पक्षप्रकारक अनुमितित्वं वा तत्र तत्तद् अनुमितित्वं भिन्नम् इत्यतः कारणमपि भिन्नं भवति इति कृत्वा न व्यभिचारः। यदि समानं कार्यं भवति कारणं तु भिन्नं भवति चेत् व्यभिचारस्य प्रसक्तिः। कार्यतावच्छेदकं समानं साधारणं परामर्शस्तु कारणं तु विभिन्नं चेत् व्यभिचारः। एकसत्त्वेपि नाम किं कारणसत्त्वेपि कार्यात् अथवा कारणभावेपि कार्योत्पत्त्या इत्यादिकं। किन्तु यदि कार्यतावच्छेदकमपि इदानीं विशिष्टं जातं तर्हि किं जातं तत्र व्यभिचारः नास्ति। यतः पक्षविशेष्यकसाध्यप्रकारक अनुमितौ
पक्षप्रकारक व्याप्यविशेष्यक परामर्शः न कारणम् इति एतावदेव तत्र इदं सम्भवति खलु इति पक्षविशेष्यकत्वम् एव सर्वत्र अनुमितो नियतमिति नवीनमतमः नवीनास्तु किं वदन्ति द्विविधातुदपि परामर्शात् पक्षसाध्यवान् इत्येन वा अनुमितिः इत्यन्ये इदं नवीनानां मतमस्ति परामर्शः यत्किञ्चित् वा भवतु इत्येव अनुमतिः तर्हि पुनः व्यभिचारस्तु अस्ति एव खलु तर्हि पक्षविशेष्यक व्याप्यविशेष्यक उभयविधपरामर्शादित्यपि इत्यर्थः कारणतावच्छेदकं च परामर्शद्वयसाधारणं व्याप्य पक्ष उभय वैशिष्ट्यावगाहि निश्चयत्वम् अतो न व्यभिचारः तर्हि व्यभिचारस्तु कथं वार्यते कारणतावच्छेदके साधारण्यं स्वीकृत्य आगम्यते कारणता इदानीं पूर्वं किं जातं कारणतावच्छेदकं भिन्नं भिन्नं कार्यतावच्छेदकं तु समानम् इति कृत्वा व्यभिचारः इदानीं कार्यतावच्छेदकमपि समानं कार्यतावच्छेदकं तु एकमेव पक्षविशेष्यकसाध्यप्रकारकनिश्चयत्वम् अनुमितित्वं तं प्रति पक्ष साध्य उभय वैशिष्ट्यावगाहि निश्चयत्वम् इति कारणतावच्छेदकम् पक्ष साध्य उभय वैशिष्ट्यावगाहि निश्चयत्वं पक्षः व्याप्यवान् इति ज्ञाने अस्ति पक्षे व्याप्यः इति ज्ञानेऽप्यस्ति पक्ष व्याप्ययोः वैशिष्ट्यावगाहि निश्चयत्वम् उभयत्र अस्ति इति कृत्वा उभयविध द्विविध परामर्श साधारणं कारणतावच्छेदकं स्वीक्रियते इति कृत्वा न तत्र व्यभिचारः द्विविधयोरपि परामर्शयोः स्वस्वाव्यवहितोत्तरत्वम् अनुमितिं प्रति तत्तद्रूपेण हेतुत्वमित्यपि केचित् केचन किं वदन्ति इत्युक्तौ एवं रीत्या समानकारणतावच्छेदकं समानं नाम पक्षसाध्य उभयवैशिष्ट्यावगाहि व्याप्य उभयवैशिष्ट्या नाम व्याप्य पक्ष उभयवैशिष्ट्यावगाहि निश्चयत्वेन न तत्र कारणतावच्छेदकत्वं तु विभिन्नमेव नाम पक्षविशेष्यक व्याप्यप्रकारक निश्चयत्वं व्याप्यविशेष्यक पक्षप्रकारकनिश्चयत्वेन रूपेण कारणतावच्छेदकत्वं तर्हि व्यभिचारस्तु कथं वार्यते इत्युक्तौ तत्तदव्यवहितोत्तरत्वं नाम कार्यतावच्छेदके पक्षविशेष्यक व्याप्यप्रकारक निश्चय अव्यवहितोत्तर अनुमितिं प्रति पक्षविशेष्यक व्याप्यप्रकारक परामर्शस्य पक्षप्रकारक व्याप्यविशेष्यक निश्चय अव्यवहितोत्तर अनुमितिं प्रति पक्ष प्रकारक व्याप्य विशेष्यक निश्चयत्वं तत्र कारणत्वं निश्चयत्वेन कारणत्वम् इति वक्तव्यमिति वदन्ति तर्हि इदं वस्तुतः गुरुभूतम् अतः एव इति केचित् इति जातं वस्तुतस्तु अनुभवानुरोधात् पक्षविशेष्यक परामर्शस्यैव हेतुत्वम् अत एव वह्निव्याप्य धूमवांश्चायमित्याकारकः पक्षविशेष्यकः एव उपनयः सर्वसम्मतः इति ध्येयम् वस्तुतस्तु इत्यनेन किमुक्तम् इत्युक्तौ वस्तुगत्या पक्ष प्रकारक व्याप्य विशेष्यक परामर्शस्य कारणत्वमेव नास्ति पर्वते वह्निव्याप्य धूमः इत्यस्य कारणत्वमेव नास्ति किमर्थं कारणत्वं नास्ति इति कथं ज्ञायते इत्युक्तौ उपनयवाक्यं कथमस्ति पञ्चावयवेषु तथा चायम् इत्यस्ति तथा चायम् इति अयम् इत्यनेन पक्षः अभिप्रेतः वस्तुतः उपनयवाक्यात् परामर्शविषयक शाब्दबोधो जायते उपनयवाक्यात् परामर्श विषयक शाब्दबोधो जायते तर्हि अयम् इति पक्षविशेष्यकः एव तत्र शाब्दबोधो जायते इत्यनेन इति उपनयवाक्य दर्शनेन किं ज्ञायते इत्युक्तौ केवलं पक्षविशेष्यकपरामर्शः एव अनुमितौ कारणमिति निश्चितं भवति अतः एतादृश शंका तदुत्तरं निरासः इत्यनेन द्विविध परामर्शः अपि कारणं भवति इति नियमः नास्ति इति वस्तुतः तर्हि अत्र प्राचीनपक्ष पक्षे किञ्चित् समाधानमुक्तं नवीनपक्षे अन्ये इत्यनेन किञ्चित् समाधानमुक्तं केचित् पक्षे केचित् इत्यादिना एकं समाधानमुक्तं वस्तुतस्तु इत्यनेन अन्यः अभिप्रायः उक्तः इति चतुर्विधः इदम् अत्र किंचित जागरूकतया तस्य साधनं